तर्हि अद्य पुनरावर्तनं कुर्मः। ये वक्तुम् इच्छन्ति कृपया हस्तम् उत्तोलयन्तु। सर्वेषामपि अवकाशः अस्ति, अतः अन्यथा अहं क्रमेण एव पृच्छामि, अकारादिक्रमेण पृच्छामि। सज्जाः भवन्तु। I will share the screen so that you can read it. Can you see the screen? Namaste Bhagini. Namaste. Bhagini, I have a doubt. Actually, I am having picture of Indian fish crow Bhagini. You did not get your question, Bhagini. Repeat again. No, I'm having a picture of Indian fish crow Bhagini. I don't remember the Sanskrit name that is given in Amarakosha. Shall I send it in the WhatsApp group, Bhagini? Yes, Bhagini, you can send it. Can I send the pictures of all the three Bhagini, fish crow and terrestrial crow and the jungle crow, so that Yes, similarity we can see the difference. Yes, yes. Astu Bhagini, dhanyavadah. Okay. From alphabetic order, shall we go? First, we'll do the prayer. गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे, न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। मङ्गलं कुर्मः अमरकोशस्य। यस्य ज्ञानदया सिन्धोः अगाधस्यानघा गुणाः, सेव्यतामक्षयो धीराः सश्रियै चामृताय च। समाहृत्यान्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः, सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम्। प्रायशो रूपभेदेन साहचर्याच्च कुत्रचित्, स्त्रीपुन्नपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित्। भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः, कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते। त्रिलिङ्ग्यां त्रिष्वितिपदं मिथुने तु द्वयोरिति, निषिद्धलिङ्गं शेषार्थं त्वन्ताथादिनपूर्वभाक्. So from here, Akhila Bhagini. Namaste Bhagini. Namaste. अत्र सिंहादिवर्गः सिंहो मृगेन्द्रः पञ्चास्यो, हर्यक्षः केसरी हरिः, कण्ठीरवो मृगरिपुर्मृगदृष्टिर्मृगाशनः, पुण्डरीकः पञ्चनखचित्रकाय मृगद्विषः, शार्दूलद्वीपिनौ व्याघ्रे तरक्षस्तु मृगादनः, वराहः सूकरो घृष्टिः कोलः पौत्री किरिः, दंष्ट्रीघोणी स्तब्धरोमा क्रोडो भूदार इत्यपि। Repeat previous line Bhagini. Varaha Sukaro. वराहः सूकरो घृष्टिः कोलः पौत्री किरिः। कोलः पोत्री किरिः। ओ अस्तु भगिनि। कोलः पोत्री किरिः, दंष्ट्रीघोणी स्तब्धरोमा क्रोडो भूदार इत्यपि। धन्यवादः भगिनी। धन्यवादः। पद्मा भगिनी, पद्मा सुरेश भगिनी। वराहः सूकरो कपिप्लवङ्गप्लवगा शाखा मृगवली मुखाः, मर्कटो वानरः कीशो वनौका अथ भल्लुके।
वृक्षाश्च भल्लभल्लूका गण्डके खड्गखड्गिनौ नुलायो महिषो वाहद्विषत्कासरसैरिभाः स्त्रियां शिवा भूरिमाया गोमायुमृगधूर्तकाः शृगालवञ्चक्रोष्टा फेरुफेरवजम्बुकाः Last line again. Shrigala. शृगाल वञ्चक्रोष्टु फेरुफेरवजम्बुकाः सम्यक्. धन्यवादः भगिनी. धन्यवादः. नेक्स्ट श्रीरञ्जनी भगिनी. नमस्ते. नमस्ते. ओथुर्बिडालो मार्जारो वृषभदंशक आकूत आकुबो त्रयो त्रयो गौधार गौधेर त्रयो गौधार गौधेय गौधेया गोपिकात्मजे. Request others to mute. Next line भगिनी. स्वावित्थु शल्यस्तल्योग्मि शलली सललं शल्यं शलं शलं शलली शललं शलं शलली शललं शलं वातप्रेमीर्वातमृगः कोकस्वीहामृगो वृकः वातप्रमीर्वातमृगः वातप्रमीर्वातमृगः कोकस्त्वीहामृगो वृकः. सम्यक्. धन्यवादः भगिनी. धन्यवादः. देविना. मृगे कुरंग वातायु हरिणा जिनयोनयः एनेयम एनया चर्माध्यम एनस्यैन उभेत्रिषु ऐनेयम. Repeat that. ऐनेयम एड्न्याश्चर्माद्यम् ऐनेयम ऐन्याश्चर्माध्यम ऐनेयमेन्याश्चर्माद्यम् ऐनेयमेन्याश्चर्माद्यम एनस्यैनम उभेत्रिषु. सम्यक् अस्ति वा? सम्यक् अस्ति. नेक्स्ट आल्सो. कदली कंदली चीनश्चमरू प्रियकावपि चमूरु प्रियकावपि समूरुश्चोति हरिणा अमी अर्जुनयोनयः समूरुश्चेति हरिणा अमी अजिनयोनयः कृष्णसार न्यङ्कु कृष्णसार रङ्गकु शंबररो. आचार्य भवती प्रोनाउंस कृत्वा. Okay, I will teach. You can repeat later. कृष्णसाररुरुन्यङ्कु कृष्णसाररुरुन्यङ्कु रङ्कुशम्बररौहिषाः रङ्कुशंबररोहिषाः पृष्ठतैनर्ष्य रोहिताश्चमरो मृगाः. सम्यक्. So if you practice daily, you will be perfect in chanting. Okay. Acharya, I tried to look. I'll look for all the recordings. If they're there, I'll also practice also. Okay.
Good. Next. Sujata Bhagini. नमस्ते. Namaste. गन्धर्वशरभो रामश्रमरोगवयशशः इत्यादयो मृगेन्द्राद्या गवाद्याः पशुजातयः. Repeat first line again. गन्धर्वशरभो रामः श्रमरोगवयशशः श्रमरो गवयशशः. अधो गन्तातु कनको व्रखः पुन्ध्वज उन्दुरः उन्दुरुर्मूषकोऽप्याकुर्गिरिका बालमूषिका चुचुन्दरी गन्धमूषी दीर्घदेही तु मूषिका. धन्यवादः भगिनी. धन्यवाद. सुमलता भगिनी. नमस्ते भगिनी. नमस्ते. सरटः कृकलासः स्यात् मुसली गृहगोधिका लोता स्त्री तन्तुवायोर्ननाभमर्कटकाः समाः नीलङ्गुस्तु कृमिः कर्णजलौकाशतपद्युभे वृश्चिकशूककीटस्यादलिद्रुणौ तु वृश्चिके. So wherever the combined pankti is there, then we have to combine that, or we have to split. Vrishchika shuka kitasyat alidrunau tu vrishchike. This is the split version. If you want to combine, vrishchika shuka kitasyat alidrunau tu vrishchike. वृश्चिकशूककीटस्याद् अलिद्रुणौ तु वृश्चिके. धन्यवादः भगिनी. धन्यवादः. सुब्बाराव महोदय. आं महोदय. धन्यवादः महोदय. नमस्कारः. वृश्चिकशोककीटस्यात् अलिद्रुणौ तु वृश्चिके. पारावतः कलरवः कपोतोऽथ शशादनः. पत्री. पारावतः कलरवः कपोतोऽथ शशादनः. पत्रीष्येन मुलोकस्तु वायसारातिपेचकौ. दिवान्धः कौशिको घूको. दिवान्धः कौशिको घूको दिवाभीतो निशाटनः. व्याघ्राटस्यात् दरद्वाजः कञ्जरीटस्तु कञ्जनः. धन्यवादः महोदय. नमस्कारः. धन्यवादः. हेमावती भगिनी. स्क्रोल् करोति वा? आम्. लोष्टपृष्ठस्तु कङ्गस्यादथ चाशक्की दिविः. Repeat the first word. लोहपृष्ठस्तु कङ्गस्यादथ चाशक्की दिविः. कलिङ्गभृङ्ग धूम्याठ अतस्याच्छतपत्रकः. दार्वाघाटोऽथ सारङ्गस्तोककश्चातकः समाः. तृकवाकुस्ताम्रचूडः कुक्कुटश्चरणायुधः. धन्यवादः भगिनी. धन्यवादः भगिनी. गीता भगिनी. हरि ओम्. चटः कलविङ्कस्यात्
अस्य स्त्रीचटकातयोः तस्य स्त्रीचटकातयोः चटक कलिविङ्गस्य विङ्गस्य तस्य स्त्रीचटकातयोः पुमपत्ये चाटकैरः स्त्रियपत्ये चटकैव सा करेटु स्यात् कृकडर्करौ समौ. These are all tongue twisters, right? By practice you can No, chant correct, easily. but every word is a tongue twister. Okay, धन्यवादः अग्रे अपि भगिनी। पठामि वा? अन्येषाम् अवकाशं ददामि। अस्तु, धन्यवादः। धन्यवादः। नेक्स्ट just a minute. Okay. व्यास महोदय। ज्योत्स्ना भगिनी। आं भगिनि क्षम्यताम्। वनप्रियः परभृतः कोकिलः पिक इत्यपि काकेतुकरटारिष्टबलिपुष्टसकृत्प्रजाः ध्वाङ्क्षात्मघोषपरभृद्बलिभृग्वायसा अपि स एव च चिरञ्जीवी चैकदृष्टिश्च मौकुलिः द्रोणकाकस्तु काकोलो दात्पूहः कालकण्ठकः आतायि चिल्लौ दाक्षाय्य गृध्रौ कीरशुकौ समौ। धन्यवादः भगिनी, सम्यक् कृतं। भाग्यलक्ष्मी भगिनी। नमस्ते महोदय। नमस्ते। आतायि चिल्लौ दाक्षाय्य गृध्रौ कीरशुकौ समौ कृङ्कौञ्चोऽथ बकः कह्वः पुष्कराह्वस्तु सारसः कोकश्चक्रश्चक्रवाको रथाङ्गाह्वयनामकः कदम्बः कलहं सस्यादुत्क्रोशः कुररौ समौ। हंसास्तु श्वेतगरुतश्चक्राङ्गामानसौकसः। धन्यवादः भगिनी। भगिनी। नमस्ते। नमस्ते। राजहंसास्तु ते चरणैर्लौहितैसिताः मलिनैर्मल्लिकाक्षास्ते धार्तराष्ट्रास्सितेतरैः। Please repeat the first line again. राजहंसास्तु ते चरणैर्लोहितैसिताः. Yes, correct. Next one. Thank you, Sharari. Me next. Yes. Malinai. Sharariratiradiश्च बलाका विसकण्ठिका.
हंसस्य योषिद्वरठा सारसस्य तु लक्ष्मणा. धन्यवादः भगिनी. धन्यवादः. व्यास महोदय. Yes, sorry, I was having audio problems. No problem. जातु काजीन पात्रा स्यात् परोष्णी तैलपायिका वर्वणा मक्षिका नीला सरघा मधुमक्षिका वर्वणा मक्षिका नीला सरघा मधुमक्षिका पतंगिका पुत्तिका स्यादंशस्तु वनमक्षिका. Second line again. Yeah, Patangika. I thought so. Patangika puttika. Hold on, sorry. Let me try again. Patangika puttika sya danshasa. I'm sorry, I'm Damshastu. making danshastu. Okay. Patangika puttika sya danshastu vanamakshika. Danshi tajjati ralpa syad gandholi varata dvayo Rungari jiruka chiri chillika cha sama imaha. धन्यवादः महोदय. अनुराधा भगिनी. नमस्कारः. नमस्ते. समौ पतङ्गशलभौ खद्योतो ज्योतिरिङ्गणः मधुव्रतो मधुकरो मधुलिन्मधुपालिनः द्विरेफ पुष्पलिङ्गभृङ्गषट्पदभ्रमरालयः मयूरो बर्हिणो बर्हि नीलकण्ठो भुजङ्गभुक् शिखावलः शिखिकेकी मेघनादानुलास्यपि. Second line again. द्विरेफ पुष्पलिङ्ग भृङ्ग षट्पदभ्रमरालयः. So द्विरेफः पुष्पलिड्भृङ्ग. द्विरेफः पुष्पलिड्भृङ्ग षट्पदभ्रमरालयः. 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 धन्यवाद भगिनी. Next one also. केकावाणी मयूरस्य समौ चन्द्रकमेचकौ. धन्यवादः भगिनी. धन्यवादः. सूर्य महोदय भगिनी. नमस्ते महोदय. नमस्ते. शिखा चौड़ा शिखण्डस्तु इच्छबर्हेण पुंसके खगे विहंग विहंगम विहाय सह शकुंति पक्षि शकुनी शकुंत शकुन द्विजाः पतत्रिपत्रि पतग पतत् पत्ररथाण्डजाः नगौ वाजि विष्किर पतत्रयः नीडोद्भवाः गरुत्मन्तः इत्सन्तो नभसङ्गमाः तेषां विशेषहारीतो मद्गुक्कारण्डवप्लवः तित्तिरकुक्कुभो लाभो जीवश्चकोरकः जीवश्चकोरकः. धन्यवादः भगिनी. Others, please raise your hand. Bala Tejaswini. कोयष्टिकष्टि
टिट्टिभको मर्तको तिकादयः गुरुत्पक्षच्छदाः पत्रं पतत्रं च तनूरुहम् स्त्रीपक्षतिः पक्षमूलं चञ्चुस्त्रोटिरुभे स्त्रियौ प्रडीनोड्डीनसण्डीनान्येताः खगकतिक्रियाः पेशीकोशोद्विहीनेण्डं कुलायोनीडमस्त्रियाम् पोतः पाकोर्भकोडिभ्यः पृथुकः रावकः शिशुः स्त्रीपुंसौ मिथुनं द्वन्द्वं युग्मं तु युगलं युगम् धन्यवादाः। अपर्णा भगिनी। अस्तु भगिनि, राम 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 एतदेव वा? आम्। स्त्रीपुंसौ मिथुनं द्वन्द्वं युग्मं तु युगलं युगम् समूहे निवहव्यूह सन्दोह विसरव्रजाः स्तोमौगनिखरव्राथ वारसङ्घात सञ्चयाः समुदयः समवायैश्च योगनः स्त्रियां तु संहतिर्वृन्दं निकुरम्भं कदम्बकं वृन्दभेदाः समैर्वर्गः सङ्गसार्थौ तु जन्तुभिः। Repeat first line again, Bhagini. समुदयः समवायश्च योगनः. So the dakara is alpa prana. Samudayah. अस्तु समुदयः समवायश्च योगनः. Second line also. स्त्रियां तु संहितैर्वृन्दं निकुरम्भं कदम्बकम्. अग्रिमं पङ्क्ति। अग्रिमं वृन्दभेदाः समैर्वर्गः सङ्गसार्थौ तु जन्तुभिः सजातीयैः कुलं यूथं तिरश्चां पुन्नपुंसकम्. सजातीयैः कुलं यूथं तिरश्चां पुन्नपुंसकम्. क्षम्यताम्। पशूनां समजोन्येषां समाजोऽथ सधर्मिणाम्. धन्यवादः भगिनी। अस्तु, धन्यवादः। राम राम। CSP, whenever you enroll, please rename. नमस्ते CSP. भगिनी। नमस्ते भगिनी। भरणीश्वरी वा? नमस्ते भगिनी। नमस्ते। Yes. पशूनां समजोन्येषां समाजोऽतः सधर्मिणां स्यानिकायः पुञ्जराक्षी तुत्करकूटमस्त्रियाम् स्यानिकायः पुञ्जराक्षी तुत्करकूटमस्त्रियाम् कापोदशौकमायूरतैतिराधीनि तद्गणे कापोदशौकमायूरतैतिराधीनि तद्गणे गृहासक्तः पक्षिमृग शेकास्ते गृहकाक्षते. Last line again. गृहासक्तः पक्षिमृगाश्चेकस्ते गृहकाक्षते. गृह्यकाश्चते. गृह्यकाक्ष्यते. गृह्यकाश्चते. गृहासक्ताः पक्षिमृगाश्चेकास्ते गृह्यकाश्चते. गृहासक्ताः पक्षिमृगाश्चेकास्ते गृह्यकाक्षते.
Grihyakascha. Shakara and chakara. Shcha. गृह्यकाश्चते धन्यवाद धन्यवादः भगिनी. धन्यवाद So we have completed one round now. So others, those who have not got the chance to chant, or if you have any doubts, let us do the doubt clarification first, and later we will do the chanting again. So once I lower all your hand. If you have any doubts, you can raise your hand. Yes, Mahodaya. CSP. Mahoday, mama Yes. नाम पद्मा इति अन्या एका अपि पद्मा इति अस्ति इति कारणात् अहं CSP इति योजितवती. अस्तु. कः प्रश्नः भगिनी? एकवारम् एवमेव अभवत्. पद्मा भवती वदतु इति महोदयः उक्तवान्. तदा अहमपि आरब्धवती, सापि आरब्धवती. तदर्थम् अहं CSP इति मम नाम योजितवती अत्र. अहं किञ्चित् विलम्बेन अत्र पञ्जीकरणं कृतवती. सिंहादिवर्गे एव अहम् अन्तः आगतवती इति कारणात् अहं ज्ञातुम् इच्छामि यदि यत् स्क्रिप्ट् एतद् देवनागर्या स्क्रिप्ट् तथा वाय्स् अपि एककाले अहं द्रष्टुं शक्नोमि वा संस्कृत फ्रॉम होम इति सैट् मध्ये इति. So as informed in the first class also, the slide will be available in the OTT. So tomorrow we will show how will you get that, and recording we need to do the recording, Bhagini. As of now we don't have the recordings. We will do it in the future and I will share. अस्तु भगिनि, अस्तु भगिनि, धन्यवादाः. अस्तु, धन्यवादाः. Devina. I had the same question. Like, where do we find the recordings and things? But now my question is answered. I forgot to lower my hand. Okay, fine. Geeta Bhagini. Bhagini, the exercises what Mahodaya did yesterday, are they available in the course page, Bhagini? No, Bhagini, it will be available along with the, in OTT only it will be available. But it will be made available, no, Bhagini? That's it. What, Bhagini? It will be made available, no? It will be available, no? Yes, it will be available. Yes. Okay, that's what I wanted to know. I'm not saying immediately, but it will be available. That those exercises and the model and things will be available, no? Yes, okay. Yes, sir, it will be available. Dhanyavad. Dhanyavadah. Raji Bhagini. Namo Namaha Bhagini. I had a question regarding the digital OTT, which has been recently started. I tried to register myself, but I'm not able to complete the registration. Is it only active in India, or is it? Is there some? No, it is. No, it is available, Bhagini. So regarding that, tomorrow the e-learning team will be informed, Bhagini. During the class only, they will come and inform. Okay. So where, from where you're registering, Bhagini? I'm trying from UAE. Okay. So I tried registering almost 5 to 6 times. All the form fields were filled, but it didn't progress after the submit button. Okay. We'll inform the team also. So tomorrow also, if you have any doubts, you can check that. Okay. Thank you. Okay. Thank you. Hemavati Bhagini. My question is also the same. I think anywhere, registering anywhere other than India, it doesn't allow us to pay in rupees, I think.
then it says the you have to pay payment it is maybe it is not allowing. Other because things, I have the same problem because I have only Indian rupee account. So I'm not able to pay it through Paytm. So this slides will not be available in the course page, right? yes, Bhagini. Then the exercises and all what Guruji gave yesterday, that also? That also available in OTT only, along with the slides. Yes. So I can come on only when I come to India. I can do. I cannot make payment to somebody and ask them to register. It's not possible. From India means payment can be done, Bhagini, if any relatives. No. From India. If I'm not coming to India right now, I'm in the US now. So next few months I may not be coming. So can I make payment to somebody else and ask them to register on my behalf? Maybe that can be done, Bhagini. Okay, I will check up whom to ask about it. You send a mail, Bhagini, for to Sanskrit from home. Which mail address I should send? Sanskrit from home at vyomalabs.in. Okay. We will check there. Okay. Thank you so much, Bhagini. Okay. Dhanyawad. Because without slides, it's very difficult. Yes. And yesterday's quiz and all was very interesting. Guruji made it very interesting. So I would like to have a look at them. Thank you, Bhagini. Okay. Dhanyawadaha. Shri Mahodaya. Hello. Namaste. Namaste, madam. Namaste, sir. Madam, yesterday one question was asked. That is Padachedam Kuruta. In which Sarangastoka Kaschataka. Sarangastoka Kaschataka is the word. Yes. Padachedaha, what was written is Sarangaha, Stokakaha, Chatakaha. Okay. But Sarangaha, if it is made, then only Tokakaha will remain, not Stokakaha. That will change, Mahodaya. We'll change so that. if Stokaka, actually the word should be Stokaka only. Yes. Stokakaha is required, then double Sakara is required. Yes. As you said, yes, double Sakara is required there. We'll change that, Mahodaya. Book also, there is only single Sakara. So there are Patha Vedas are there. Even we have, when we were preparing the slides, no? Somewhere it has been written as Sarangaha Stokakaha. Somewhere it is like Saranga Tokaka. Stokaka is correct because Stokaka is the correct answer. Stokam Sarangaha is also correct because it should be in Prathama Vibhakti Ekvachana only. Yes. Stokakaha is there because the further word is Chatakaha. Chatakaha is there, for which Shakara is also there. Yes. That means Stokakaha, Chatakaha. Like that, Sarangaha, it should have been. In that case, double Sakara is required. Yes, Mahodaya. Yes, you are right. We'll change that. Dhanyawadaha. Thank you. Any other questions? Okay. So maybe from here, the recording is not available. I heard that. So just I will do the revisions. Those who have not attended the class, for them, it may be useful. For that reason, just I will do the revisions. Will not take much time. So for Rajahamsa, Rajahamsastu
te chanchu charanaiर्लोहितैः सितैः. So for Rajahamsa, flamingo. Basically, for that, the synonym is Rajahamsa. And Mallikaksha, goose. It is a kind of a Hamsa. So for that, Mallikaksha is the synonym. So how it looks means Malinaihi. So it looks like dirty, like that. So that is known as Mallikaksha. And Dhartarashtra. So Dhartarashtra, which birds chanchu, beak and feet are in black color, that is known as Dhartarashtra. And this is also kind of a goose, type of goose. And Sharari Ati Adi. So this is for a small crane, that is known as Sharari Atihi, Shararihi, Atihi, Adihi. So all are Ikaranta Pullinga Shabdas. So Balaka Bisakantika. This is a type of a duck or a female version of Bakabheda. So that is known as Balaka and Bisakantika. So next one is swan. Female of swan is known as Varata. And the female of Kshameta. One minute. So female of Sarasa, the crane, Indian crane, is known as Lakshmana. And for bat, Jatuka and Ajinapatra. Jatuka and Ajinapatra for bat. For cockroach, Tailapayika and Paroshni. Tailapayika, Paroshni. So in the usage from those who have attended the Samskrita Bharati Shibiras, there maybe we have heard Tailapaha. So in Amarakosha, Amarasimha says Tailapayika. And for fly, Varvana, Makshika, Neela. All are in Strilinga. And for Madhumakki, what in Hindi they say. So honeybee, for honeybee, Saragha, Madhumakshika. It is known as Saragha and Madhumakshika. This is Patangika Puttika. This is a kind of Madhumakshika that is known as Patangika Puttika. And Vanamakshika, which is seen in the forest, that is known as Damshaha. Damshaha Vanamakshika. And type of a forest fly, that is known as Damshi. And the Varata, that is known as Gandholi Varata. So the Varata word is in Pullinga is also there and Strilinga is also there. Varataha, Varatau, Varataha, Pullinga Rupani, Varata, Varate, Varataha. This is the Strilinga forms. And Jillika, cricket, the insect, what we say. For that, the synonyms are Bhringari, Jhiruka, Chiri, Jillika. These all are in Strilinga Shabdas. So if you observe here, Bhringari, Jhiruka, Chiri, Jillika cha sama imaha iti. Imaha Strilinge santi. Strilingam tatra jyotayati.
So next, Samau Patanga Shalabhau. So the grasshopper is known as Patangaha Shalabhaha. Khadyota. So in Kannada Bhasha, Minchuhula, they say. So that is known as Khadyotaha Jyotiringanaha. So it flashes in the night. So Jyotiringanaha. Next one is B. Madhuvrataha, Madhukaraha, Madhulit, Madhupali, Madhupaha, Ali, Dvirepaha, Pushpalit, Bhringaha, Shatpadaha, Bhramaraha. Ali iti एतानि पर्यायपदानि भवन्ति बी भ्रमरस्य पर्यायपदानि. So next one is for peacock. So for peacock, Mayuraha, Barhinaha, Barhi, Neelakantaha, Bhujangabhuk, Shikhavalaha, Shikhi, Keki, Meghanadhanusali. Ete Mayurasya पर्यायपदानि भवन्ति. So the Kekavani Mayurasya, the sound, not the cry here, the sound of Mayura, of peacock, is known as Keka. Mayuraha katham shabdam karoti? Keka shabdam karoti. For dog we say Shunakaha bhashati, the sound. Vyaghraha garjati. In the same way, Mayuraha Keka shabdam karoti. So that is Mayuravani is known as Keka. And in the tail, the what we see, the Chandrakriti shape, that is known as Chandraka Mechaka. The basically it is called eye of peacock in the tail which is there. So that is known as Chandrakaha Mechakaha. And the Shikha crest is known as Shikha Chuda. Shikha Chuda, both are in Strilinga. And the tail is known as Shikhandaha Pichabarham. Pichabarham is Napumsakalinga. So Pichabarhe Napumsake. So the Pichabarha word is in Napumsaka. So from the line, if you observe, Pichabarham is Napumsakalinga. Shikhanda is Pullinga. Shikhandaha. So next, for Khaga, for Pakshi, for bird, there are so many Paryaya padas are there. Paryaya Shabda, synonyms are there. So what are there? Khage, for Khaga or for bird, these are the synonyms. Amarasimha says, Khage ete shabdaha bhavanti. What are those? Khagaha, Vihangaha, Vihagaha, Vihangamaha, Vihayasaha, Shakuntihi, Pakshi, Shakunihi, Shakuntaha, Shakunaha, Tvijaha, Patatri, Patri, Patagaha, Patat iti asti va? Patat, Patat, Patrarathaha, Andajaha, Nagaukaha, Vaji, Vikiraha, Vishkiraha, Patatri, Nidodbhavaha, Garutmantaha, Garutmat iti pratipadikam, Pitsat, Nabhasangamaha. These are the synonyms for Khaga, for bird. Tesham Visheshaharito Madguh Karandava Plavaha. Tesham. So now the category of birds, it has been started. So Tesham Visheshaha, Teshu, in the category of birds. Other birds are also included. So earlier we got to know the pigeon and Mayura, etc. So kind of that jati is mentioned here. So Harita is kind of a pigeon.
Madguhu is a kind of a aquatic bird. And Karandavaha Plavaha is a kind of a duck. Titirihi, so the partridge is known as Titirihi. And the wild cock is known as Kukkubaha. And the lava is, which is lives in the, what they say, Bande Kalliro Kade. So that is known as lava. And Jeevan Jeevaha. So the turkey bird is known as Jeevan Jeevaha. Chakorakaha. Chakoraka Pakshi. So Chakorakaha. So these are the type of birds which are mentioned in Amarakosha. So if you have from 511, Mahodaya has taught, I think. So यदि प्रश्नाः सन्ति चेत् हस्तम् उत्तोलयन्तु, otherwise you can chant one more time. Yes, Padma Bhagini. विहाय सकारान्तः वा विहायाः प्रथम एकवचनं समीचीनं वा? इति शब्दः भवती विहायसः इति उक्तवती, अतः अस्तु, धन्यवादः. अस्तु. Yes, Anna Bhagini. Namaste. Damsha comes from the fact that the fly can bite. Damsha. Yes, that can be dashati ityeva. Dhanyavadaha. अन्ये प्रश्नाः सन्ति वा? So vihayas is sakaranta shabda, vihayaha. So akashasyapi vihayas iti paryaya padam asti. Vihayaha, vihayasau, vihayasaha is the what prathama forms. Tarhi punaha ekaram parayanam kurmaha. Those who have not chanted, please raise your hand. Sonia Bhagini. Namaste. Namaste. Simho mrigendrah panchasyo haryaksha kesarih karihi kanthi ravo mrigaripuhu mrigadrishtir mrigashanaha pundarika panchanakha chitrakaya mrigadvishaha Shardula dvipinau vyagre tarakshustu mrgadanaha Baraha sukaro grishtihi kolah potri kirih kitihi Damstri khoni stabdharoma krodo thurada ityapi. Krodo
क्रोधो भूदार इत्यपि सम्यक् धन्यवादः। धन्यवादः। हरिहरन् महोदय। कपिप्लवङ्ग प्लवङ्ग शाखामृगवलीमुखाः मर्कटो वानरः कीशो वनौका अत पल्लुके। Repeat first line again. कपिपल्लवङ्ग कपिप्लवङ्ग शाखामृग वलिमुखाः मर्कटो वानरकीशो वनौका अत पल्लुके। वृक्षाश्च फल्लभल्लुका गण्डके कट्किनौ लुलायो महिषो वाकद्विषत्कासरसैरिभाः। धन्यवादः भगिनी। धन्यवादः। शारदा भगिनी। स्त्रियां शिवा भूरिमाय गोमायु मृगधूर्तकाः शृगालवञ्चक्रोष्ठु फेरवजम्बुकाः ओतुर्बिडालो मार्जारो वृषदंसक आखुभुक् त्रयो गौधेया गोधिकात्मजे श्रावित्तु शल्यस्तुल्लोम्नि शललं शलं। Repeat again. श्रावित्तु शल्यस्तल्लोम्नि शललं शलं। धन्यवादः भगिनी। धन्यवादः भगिनी। राधा भगिनी। वातमृगः कोकस्त्विहामृगो वृकः। Repeat again. वातप्रमेर्वातमृगः कोकस्त्विहामृगो वृकः मृगे कुरंगवातायु हरिणाजिनयो नयः। ऐणेयम् एण्यावाद्यम् एनस्यैनम् उभयत्रिषु कदली कन्दली चीनश्चमूरुप्रियकावपि समूरुश्चेति हरिणा अमी अजिनयो नयः। कृष्णसाररञ्कुशम्बररौहिषाः गोकर्णपृषत्तैनर्ष्यरोहिताश्चमरो मृगाः गन्धर्वशरभो रामस्रुमरो गवयः शशः इत्यादयो मृगेन्द्राद्या गवाद्याः पशुजातयः। धन्यवादः। शार्वरी। अधो गन्ता तु खनको वृकः
वृकः पुन्ध्वज उन्दुरः उन्दुरुर्मूषिकोऽप्याखुर्गिरिका बालमूषिका चुञ्चुन्दरी गन्धमूषी दीर्घदेही तु मूषिका सरटः सरटः कृकलासास्यां नुसली गृहगोधिका पाठयामि अनुवदतु सरटः कृकलासस्यात् सरटः कृकलासस्यात् सरटः कृकलासस्यात् मुसली गृहगोधिका मुसली गृहगोधिका सरटः कृकलासस्यान्मुसली गृहगोधिका सरटः कृकलासस्यान्मुसली गृहगोधिका सरटः कृकलासस्यान्मुसली गृहगोधिका लूते तन्तुवायोर्ननाभमर्कटका समाः पुनः वदतु लूतास्त्रीतन्तुवायोर्ननाभकर्कटकाः समाः न लूतास्त्रीतन्तुवायोर्ननाभमर्कटकाः समाः मर्कटकाः समाः लूतास्त्रीतन्तुवायोर्ननाभमर्कटकाः समाः सम्यक् अभ्यासं करोतु श्रीविद्या बालकृष्णन् भगिनी अस्तु अनन्तरम् अवकाशं कल्पयामि विद्या के भगिनी नीलङ्गुस्तु कृमिः कर्णजलौकाः शतपद्युभे वृश्चिकशूककीटस्याद् दलिद्गुणौ तु वृश्चिके so if you split how you have to split स्याद् अलिद्गुणौ स्याद् अलिद्गुणौ तु वृश्चिके पारावतः कलरवः कपोतोऽथ शशादनः पत्रीष्येन उलूकस्तु वायसारातिपेचकौ दिवान्दः कौशिको घूको दिवाभीतो निशाटनः व्याघ्राटस्याद् भरद्वाजः खञ्जरीटस्तु खञ्जनः धन्यवादः भगिनी धन्यवादः प्रत्यभिज्ञा भगिनी प्रत्यभिज्ञा मुत्तुलक्ष्मी भगिनी राम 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 लोहपृष्ठस्तु कङ्कस्यादथ चाशः किकीदिभिः
कलिङ्गभृङ्गधूम्याटा अथ स्याच्छातपत्रकः दर्वाघाटोऽथ सारङ्गस्तोकश्चातकः समाः. So in the first line, the second pada, athasyaachhatapatrakah. कलिङ्गभृङ्गधूम्याटा अथ स्याच्छतपत्रकः. Next one. दार्वाघाटोऽथ सारङ्गस्तोकश्चातकः समाः. सम्यक्. Next one also. कृकवाकुस्ताम्रचूडः कुक्कुटश्चरणायुधः चातकः कलविङ्कस्यात् तस्य चटकः कलविङ्कस्यात्. चटकः कलविङ्कस्यात् तस्य स्त्री चटकातयोः. सम्यक्. धन्यवादाः भगिनी. नेक्स्ट ऋषिकेश. रुमपत्ये चाटकैरः स्रपत्रे चटकैव सा कर्करेटुः करेटुः स्यात् कृकणक्रकरौ समौ वनप्रियः परभृतः कोकिलः पिक इत्यपि काकेतुकरटारिष्ट बलिपुष्टसकृत्प्रजाः स्वांशात्मघोषपरभृत् बलिभुग्वायसा अपि स एव च चिरञ्जीवी चैकदृष्टिश्च मौकुलिः द्रोणकाकस्तु काकोलः दात्यूहः कालकण्ठकः आतायि चिल्लौ दाक्षाय्य वृद्ध्रौ कीरशुकौ समौ आता पृङ्कौञ्चोतपकः कहवः पुष्कराः वस्तुसारसः कोकश्चक्रश्चक्रवाकः रथाङ्गाः वयनामकः कादम्बः कलहंसः स्यात् उत्क्रोशकुररौ समौ. धन्यवादः. व्यास महोदय. नमस्कारः. Yes, नमस्ते. मम नाम श्रीकटी. हंसास्तु श्वेतगरुतः चक्राङ्गा मानसौकसः राजहंसास्तु ते चरणैर्लोहितैस्थिताः मलिनैर्मल्लिकाक्षास्ते धार्तराष्ट्रास्थितेतरैः शरारिराटिराडिश्च बालकाभिसकण्ठिका विसकण्ठिका हंसस्य योषिद्वरटा सारसस्य तु लक्ष्मणा सपत्रा स्यात् परो जतुकाजिनपत्रा स्यात् परोष्णी तैलपायिका पर्वणामक्षिका नीला सरघा मधुमक्षिका वर्वणामक्षिका नीला सरघा मधुमक्षिका पतङ्गिका पुत्रिका स्यात् दंशस्तु वनमक्षिका दंशस्तु अल्पप्राणः. क्षम्यतां. दंशस्तु वनमक्षिका दंशी तज्जातिरल्पा स्यात्
गन्धोलीवरटाद्वयोः भृङ्गारीझीरुकाचीरी झिल्लिका च समा इमाः समौ पतङ्गशलभौ खद्योतो ज्योतिरिङ्गणः मधुव्रतो मधुकरः मधुपालिनः द्विरेफपुष्पलिद्भृङ्ग षट्पदभ्रमरालयः मयूरो बर्हिणो बर्हि नीलकण्ठो भुजङ्गभुक् शिखावलः शिखीकेकीं मेघनादानुलास्यपि। धन्यवादः। देविना केकावाणी मयूरस्य समौ चन्द्रकमेचकौ शिखाचूडा शिखण्डस्तु पिच्छभरः नपुंसके खगे विहगं विहाय सह शकुन्ती पक्षि शकुन्तः शकुन द्विजाः पतत्रिपत्रिपतग पतत पतत्पत्ररथाण्डजाः नगौ कोवाजि विविष्किर पतत्रयः नीडोद्भवाकुरमन्त पित्सन्तो नभसङ्गमाः तेषां विशेषाहरितो मद्गुः कारण्डवः प्लवः तेषां विशेषाहरितो मद्गुः कारण्डवः प्लवः तित्तिरि कुकुभोलावो जीवश्च कोरकः तेषां विशेषाः कोयष्टिकादयः कोयष्टिकष्टिभको वर्तको वर्तिकादयः गरुत्पक्षच्छदाः पत्रम् गरुत्पक्षच्छदा पतत्रं च तनूरुहम् स्त्रीपक्षति पक्षमूलं चञ्चुस्त्रोतिरुभे स्त्रियौ प्रडीनोड्डीन सण्डीनान्येता गगति क्रिया। धन्यवादः। अरुणा भगिनी बालतेजस्विनी पेशी कोशोद्विहीनेण्डं कुलायो नीडमस्त्रियाम्
पोतः पाकोर्भको डिभः पुक्कः शावकः शिशुः स्त्रीपुंसौ मिथुनं द्वन्द्वं युग्मं तु युगलं युगम् स्त्रीपुंसौ मिथुनं समूहे निवहव्यूह सन्दोह विसरव्रजाः स्तोमौघनिकरव्रातवारसङ्घातसञ्जयाः समुदायः समवायश्च योगणः स्त्रियां तु संहतिर्वृन्दं निकुरम्बं कदम्बकं वृन्दभेदाः समैर्वर्गः सङ्घसात्तौ तु जन्धुभिः वृन्द सजातीयैः कुलं यूथं तिरश्चापुंसकम् पशूनां समजोऽन्येषां समाजोऽथ सधर्मिणाम् चाण्डिकायः कुञ्जराशीतुत्करः कूटमस्त्रियाम् कापोतशौकमायूरतैत्तिरादीनि तद्गणे तैत्तिरादीनि तद्गणे गृहासक्ताः पक्षिमृगाश्च धन्यवादाः। इति सिंहादिवर्गः धन्यवादाः। So tomorrow other details will be given. पुनः श्वः मिलामः। धन्यवादाः। राम राम राम।